नमः सभाभ्य सभापतिभ्यश्च इदानीम् अर्वाचीन ज्योतिर्विज्ञान पत्रेस्मिन् चतुर्दशः पाठः शुक्र ग्रह स्वरूपं मया भवतां समक्षम् उपस्थाप्यते। अयि भो छात्राः मित्राणि च, अद्यतनीयः जः खलु पाठः वर्तते शुक्र ग्रह स्वरूपं। शुक्रस्य कीदृशं स्वरूपं वर्णितं वर्तते अस्माकं ज्योतिषशास्त्रे न केवलं गणिते अपि च संहितायां फलिते शुक्रस्य विविधमानादि परिज्ञाने अर्वाचीन मते च कीदृशं स्वरूपं शुक्रग्रहम् अधिकृत्य ग्रन्थेषु प्रतिपादितं वर्तते एतत् सर्वम् अपि स्फोटयामि तावत्। प्रत्येकस्यापि पाठस्य किमपि उद्देश्यं भवति, उद्देश्यम् अधिकृत्य एव पाठस्य निर्माणं जायते। पाठस्य अध्ययनम् अपि छात्राः तथैव कुर्वन्ति येन पाठस्य उद्देश्यस्य परिपूर्तिः भवेत्। इति कृत्वा अस्य पाठस्य उद्देश्यानि निम्नलिखितानि सन्ति, यथा भवद्भिः दृश्यन्ते। पश्यन्तु तावत्, शुक्रस्य स्वरूपज्ञाने दक्षता आगमिष्यति, अर्थात् अयं पाठः यः पठिष्यति स शुक्रस्य स्वरूपज्ञाने दक्षता प्राप्तुं समर्थो भविष्यति। एवमेव शुक्रस्य बिम्बात्मकं कलात्मकं मानं च ज्ञातुं निपुणो भविष्यति। कीदृशं बिम्बात्मकं मानं तस्य वर्तते, योजनात्मकं मानं च कीदृशं प्रतिपादितं वर्तते, तस्य परिवर्तनं कलात्मकं माने केन प्रकारेण अस्माकं शास्त्रे प्रतिपादितं वर्तते, एतस्य ज्ञानम् अत्र प्रतिपादितं वर्तते। एवमेव शुक्रस्य पृष्ठे वायुमण्डलानां ज्ञानं भविष्यति, अर्थात् शुक्रस्य पृष्ठे कीदृशी स्थितिः वर्तते, कीदृशं तत्र मानादिकं च प्रतिपादितं वर्तते, वायुमण्डलसदृशानां विविधविषयाणां सङ्ग्रहः तत्र वर्तते न वेति वा इत्यादयः विषयाः अत्र प्राप्यन्ते। एवमेव शुक्रे संक्रमणस्य ज्ञाने दक्षः भविष्यति, अर्थात् शुक्रग्रहे संक्रमणं यदि भवति चेत् केन प्रकारेण भवति, शुक्रग्रहे तापस्य व्यवस्था वर्तते तर्हि कीदृशी वर्तते, एतादृशाः बहवः विषयाः अत्र निवेशिताः सन्ति पाठेऽस्मिन्। पश्यन्तु तावत्, तत्र ब्रह्मणा सृष्टिप्रक्रियया आदौ भचक्रं संस्थाप्य तदनन्तरं ग्रहादीनां संस्थापनं च कृतम्। ब्रह्मनिर्मितसृष्टौ भूकेन्द्राभिप्रायेण ग्रहाणां व्रताकारे पथि तृतीयकक्षायां शुक्रः अस्माकं दृष्टिपथे आयाति। दीर्घवृत्तीयकक्षायां सूर्यकेन्द्राभिप्रायेण सूर्यनाभिस्थिताभिप्रायेण वा द्वितीयकक्षायां दीर्घवृत्ताकारवद् दृश्यते। एवं बुधं विहाय शुक्रः सर्वग्रहापेक्षया समीपतमो सूर्यस्य वर्तते, एवम् अस्माभिः दृश्यते पठ्यते च। पुरातनकालाद् अयं सर्वत्र परिचित आसीत्। एवमिव लोकव्यवहारे च शुक्रः सायंकालीन प्रातःकालीन तारक नामना लोके प्रसिद्धः वर्तते, अर्थात् प्रातःकालीनकालिकः या तारा वर्तते स शुक्रपदेन वाच्यः। इदानीमपि ग्राम्यजीवनेषु शुक्रस्य ज्ञानं सर्वैः अङ्गीक्रियते। प्रातः सायंकाले च कृषकः स्वयमेव तावत् वदन्ति यत् अयं शुक्रः वर्तते, सर्वेषु सुष्ठुतमः, अतीव सुन्दरम् एतस्य स्वरूपं वर्तते। स्वकीयस्वरूपवशादेव शुक्रस्य गुणवैशिष्ट्यम् अपि वर्तते। अतस्मादेव कारणात् यदि सौन्दर्यप्रसाधन सम्बन्धितं सौन्दर्यसम्बन्धितं किमपि ज्ञानं फलितशास्त्रे प्रतिपादितं वर्तते तर्हि शुक्रं विना न सम्भवति, तज्ज्ञानं शुक्रं विनैव कदापि न कर्तुं शक्यते। एवमेव न केवलं भारतदेशेषु अपि च ग्रीसदेशेषु पश्चात् देशेषु अपि एतस्य ज्ञानं सारल्येन कर्तुं शक्यते, यतो हि सूर्यस्य सामीप्यात् शुक्रः सर्वाधिकः जाज्ज्वालमानो ग्रहः वर्तते। तस्य च एवं च सूर्यस्य उदितस्य पश्चात् पूर्वे पश्चिमे वायं शुक्रः दृश्यते।
सारल्येन अस्माभिः एतस्य ग्रहस्य दर्शनं कर्तुं शक्यते। एवमेव यस्मिन् काले शुक्रः सूर्यस्य अपेक्षया अंशादिमानेन स्वल्पः भवति तदा सूर्योदयस्य पूर्वे पूर्वदिशि अस्माकं दृष्टिपथे समागच्छति आयाति च। एवमेव यदि रास्यादिभिः अंशादिभिः अधिकः स्यात् तदा सूर्योदयात् पश्चात् तस्य सन्दर्शनम् अस्माभिः कर्तुं शक्यते। एवं रविकिरणनिकर प्रभावात् दिवायाम् अस्य सन्दर्शनम् अस्माभिः न प्रतीयते। अतस्मादेव कारणात् सूर्यास्तस्य कालस्य अर्थात् सूर्यास्तकाले एव अयं शुक्रः पश्चिम दिशि जाज्वालमानं प्रज्वलितमानं वा दृश्यते। एतादृशमेव कारणं शास्त्रेषु अङ्गीकृतं वर्तते यत् प्रातःकालीनसन्ध्याकालीनतारानाम्नि संज्ञा लोकेषु दत्ता सफलीभूता च दृश्यते शुक्रग्रहविषये। एवं यदि अस्य अन्यद् यद् वैशिष्ट्यम् अस्माभिः परिगण्यते यद् अस्य चाक्षुष्कोटिः कियन्मिता भवति तर्हि सार्धचतुर्परिमिता एव भवति। परन्तु यदि अस्य अन्तर्भास्वरत्वेन विवरणानां विकिरणानाम् अध्ययनम् अस्माभिः क्रियते चेत् परिभ्रमणपथे पृथिव्याः परिक्रमणं चतुर्विंशत्यधिकशतत्रय दिनेषु भवति किन्तु सूर्यस्य तावत् किमपि अन्तरं भजते। दीर्घवृत्ताकारकक्षायां मध्यमकर्णः यद्यपि बहुमानेषु प्रदर्शितं वर्तते अत्यधिकमानेन प्रदर्शितं वर्तते अस्माकं शास्त्रेषु। एवम् अस्य उत्केन्द्रिता सौरमण्डलेषु यद् वर्तते अस्य तदपि अस्माकं शास्त्रेषु निबद्धं वर्तते। यदि शुक्रस्य स्वरूपविषये अस्माकं दृष्टिः समागच्छति तर्हि गणेशदैवज्ञमतेन तस्य मध्यमागतिः सूर्यमध्यमगतितुल्यैव वर्तते। अस्य शीघ्रोचस्य केन्द्रगतिः तावत् एवं त्रिसप्ततिकलापरिमिता वर्तते। ग्रहाणां स्पष्टीकरणे अस्माकम् आचार्यैः शुक्रग्रहस्य स्पष्टीकरणाय तावत् फलद्वयस्य संस्कारविशेषस्य चर्चा कृता वर्तते। न केवलं मन्दफलेन अपि तु शीघ्रफलस्यापि संस्कारः तत्र करणीयः। शीघ्रफलसंस्कारं विना तस्य संसिद्धिः न जायते। अतस्मादेव कारणात् फलद्वयस्य संस्कारवैशिष्ट्यम् अन्यच्च ये केऽपि संस्काराः सन्ति अन्यच्च येऽपि स्पष्टाधिकारोक्तनियमः उपक्रमश्च वर्तते तादृशानां समीसं संस्कारविशेषम् अस्माभिः संस्क्रियते तदा शुक्रस्य स्पष्टीकरणं भवति। अधुना तु दीर्घवृत्ताकारवद् अतिपरवलयादिमाध्यमेन संस्कृतं कृत्वा शुक्रस्य स्पष्टीकरणं क्रियते। दृश्यवृश्यशकस्य अस्य बिम्बमानस्यमानम् एकादश विकलातः सप्तषष्टि विकलापर्यन्तं कालभेदेन प्राप्यते। भूपिण्डस्य सामीप्यात् वायुमण्डलस्य उपस्थितिः पिण्डेऽस्मिन् वर्तते। यदि अस्माभिः अस्य शुक्रस्यास्य अन्यरीत्या यदि गणना क्रियते चेत् सामान्यगणितेन यत् शुक्रस्य परं भास्वरत्वं लघुयुतेः षट्त्रिंशत् दिनानि पूर्वं पश्चात् वा भवति। एवं च तत्तु सूर्यान्तरम् एकोनचत्वारिंशत् कला च पञ्चमीतिथौ चन्द्रकलाद् दृष्टिपथे प्राप्यते। यदि शुक्रस्य सूर्यस्य च स्थानं पूर्वविदितं भवेत् तदा दिवायां शुक्रः सूर्यस्य समीपं दृश्यते न केवलं चक्षुषा अपि च दूरदर्शकप्रभृति यन्त्रेभ्यः। यदि समग्रतारूपेण पाठस्यास्य अध्ययनम् अस्माभिः क्रियते चेत् पश्यन्तु कीदृशं लघुस्वरूपं तस्य भवतीति। शुक्रस्य स्वरूपविषये स्वरूपम् अधिगम्यते तस्य परिक्रमणस्यास्य अध्ययनम् अस्माभिः क्रियते। एवमेव दृष्टि वायुमण्डल तापक्रमः संक्रमणप्रभृतीनां विषयाणाम् अध्ययनम् अत्र सारल्येन अस्माभिः कर्तुं शक्यते।
शुक्रः वस्तुतः यदि बुधं विहाय शुक्रस्य अध्ययनम् अस्माभिः क्रियते तदि तर्हि सूर्यस्य अतीव समीपतमोऽयं ग्रहः वर्तते। एतादृशी परम्परा बहुकालावधि प्राचीना वर्तते। शुक्रपरितं कीदृशं भ्रमणं भवति, कथं च तस्य परिभ्रमणकालः भवति, एतस्य व्याख्यानं मया भवतां पुरस्तात् उपस्थापितम्। इदानीं यः पक्षः वर्तते विचारणीयः, स वर्तते यत् कीदृशी वर्तते दृष्टिः शुक्रे शुक्रग्रहे कलाश्च। तस्य द्युतिकालः अष्टचत्वारिंशत्यधिकपञ्चशतदिनानि भवन्ति, अर्थात् एतद् दिनानन्तरे एव अस्य द्युतिकालः भवति। यतः पञ्चद्युतिकालः अष्टवर्षसमः, अत एव अष्टवर्षानन्तरं शुक्रस्य पूर्ववद्रूपाणि दृश्यन्ते। लघुद्युतेः तावत् एकसप्ततिदिनानि पूर्वे पश्चात् वा अन्तरं भवति, परम् अस्य अन्तरं तावत् सूर्यात् कोणीयदूरत्वम् चत्वारिंशत् अंशपरिमितमेव भवति। यतः शुक्रग्रहः यः भवति, शुक्रस्य यस् विचारश्च अस्माभिः क्रियते तद्वर्तते यत् कथं शुक्रस्य गणना अस्माकं शास्त्रे कला अनुरोधेन कर्तुं शक्यते चेत् किं भवति, सूर्यास्ताद् पश्चात् सूर्योदयात् पूर्वं वा होरात्रपर्यन्तं स दृश्यते। ईदृशी स्थितिः तावत् षड्पञ्चाशत्यधिकैकोनविंशतितमे ख्रिष्टाब्दे आगच्छत्। एवमेव एतादृशी स्थितिः अस्माभिः दृष्टा आसीत् तावत्। पश्यन्तु तावत् कीदृशीम् आकृतिमत्र वर्तते अल्पग्रहयोर्बुधशुक्रयोर्गतिविशेषे। अत्र यदि अध्ययनम् अस्माभिः क्रियते, यदि ग्रहाणाम् आलेखस्य परिचयः च यदि दीयते, तर्हि ग्रहो बुधः शुक्रो वा, रविः भूभूमिः, ग्रह एकम् इति स्थाने रविग्रह दृक्सूत्रै शुक्रसूत्रैक्यात् रविग्रहौ समौ भवतः, ग्रह त्रयम् इति स्थाने च तथा भवतः, अतः प्रथमादिजोगान् आरभ्य प्रथमस्थाने समीपजोगः, द्वितीये दूरजोगः इति परिभाषा। एतादृशमेव स्वरूपम् अस्माकं शास्त्रे सारल्येन तावत् ज्ञातुं शक्यते, कर्तुं वा शक्यते शुक्रग्रहस्य। यदन्यद् वैशिष्ट्यं वर्तते अस्य ग्रहस्य, स वर्तते यत् कीदृशं शुक्रस्य तावत् यत् परिमाणात्मकं मानं वर्तते, एव अथवा शुक्रस्य यद् तापवैशिष्ट्यं वर्तते तज्ज्ञानं कथम् अस्माभिः कर्तुं शक्यते। एवं शुक्रग्रहस्य यदि वैशिष्ट्यम् अस्माभिः चक्रे प्रदर्श्यते चेत् किं भवति, स्पष्टार्थं पश्यन्तु तावत् कि अस्य ज्योतिः कदा भवति, कस्मिन् दिनाङ्के प्रधानज्योतिः सञ्जाता, एवं भवतां पुरस्तात् दृश्यते इदं स्वरूपम्। अन्यः यद् वैशिष्ट्यं वर्तते तत् वर्तते यत् शुक्रग्रहस्य अक्षभ्रमणं कीदृशम् अत्र वर्तते, शास्त्रे तु केन प्रकारेण अङ्गीकृतं वर्तते शुक्रस्य अक्षभ्रमणम् अधिकृत्य। सूर्यस्य अतिभास्वरत्वात् सान्ध्यप्रकाशे प्रभातवेलायां सायं वेलायां वा शुक्रग्रहस्यावलोकनं सर्वोत्तमं, तथापि तस्य पृष्ठे कानिचित् चिह्नानि न दृश्यन्ते। समश्रृङ्गशुक्रे कानिचित् चिह्नानि महाप्रयत्नैः वेधेन वा दृश्यतां यान्ति, परन्तु काले काले परिवर्तनशीलानि तानि वायुमण्डलोद्भूता विकारा एव। एवमेव शुक्रस्य अक्षभ्रमणकालनिर्धारणम् अतीव दुष्करं तावद् भवति। अतस्मादेव कारणात् तावत् वैदेशिकैः कैसिनीमहोदयेन एवं त्रूटर्महोदयेन च अस्य स्वरूपविषये यादृशी गणना कृता येन प्रकारेण अक्षभ्रमणकालनिश्चयीकृतः, स तु अधुना बहु मतमिदम् अक्षभ्रमणकालः 30 दिनमितः आयाति। परन्तु अस्य संसाधनम् अतीव सरलं नास्ति, दुष्करम् इव प्रतीयते तावत्। यद् अन्यद् वैशिष्ट्यं वर्तते शुक्रस्यास्य ग्रहस्य, यद् शुक्रग्रहस्य सुपृष्ठम् एवं च वायुमण्डलस्य स्वरूपं कीदृशं वर्तते,
कथम अस्माकं शास्त्री एतस्य प्रभावम् अंगीकृतं वर्तते चरहि पश्यन्तु तावत् शुक्रस्य परिच्छेपण शक्तिः तावत् यदि गृह्यते चेत् किं भवति सतु अतीव न्यूना वर्तते तर्हि सतु एकातपि न्यूनतमो भजते अचिरात पूर्व पतितव हिमस्यापि परिच्छेपिणी शक्तिः ईदृशी एव वर्तते एकादपि न्यूनः अत एवम् अनुमीयते यत् ग्रहौ अयम् अधिकांशतया सम्पूर्णतया वा मेघावृत्ते धूमिलवायुमण्डलावृत्ते वा शुक्रे वायुमण्डलं वर्तते इति निश्चितम् एव शुक्रो यदा बिम्ब सूर्यबिम्बे संक्रमणं करोति तदा तस्य श्यामलबिम्बं परितः किञ्चित् भास्वत परिमण्डलं दृश्यते संक्रमणकाले वेधेन निश्चीयते यत्र शुक्रवायुमण्डलस्य परिमाणं तावत् पञ्चाशत् क्रोशार्ध मितमेव परन्तु कानि तानि तत्त्वानि सन्ति तत्रेति न कोऽपि निश्चयो जातः अनेन प्रकारेण एतस्य वायुमण्डलस्य ज्ञानम् अस्माभिः कर्तुं शक्यते पाठेऽस्मि कीदृशः अत्र वर्तते तापक्रमः अर्थात् तापक्रमस्य प्रभावः तापजनितजदवैशिष्ट्यं शुक्रस्यास वर्तते स कीदृशमिति वर्तते तर्हि प्रकाशितभाग्यस्य तापक्रमः पञ्चपञ्चाशत् सेण्टिग्रेड् मितं वर्तते एवमेव अप्रकाशितभागस्य तावत् विंशति सेण्टिग्रेड् मितः एव तापक्रमः वर्तते परन्तु कार्बन् डैआक्साइड् वाष्पं तापक्रमं वर्धयति अत एव अस्य शुक्रस्य तावत् पृष्ठे तापक्रमः मन्ये यत् शत सेण्टिग्रेडाधिको भविष्यति तत्र धूमिलमयप्रभञ्जनाः सर्वदा चलन्तो दृश्यन्ते एवमेव शुक्रस्यास्य यदि चर्चा अस्माभिः क्रियते यत् फलितशास्त्रे कीदृशम् अस्य स्वरूपं प्रतिपादितं वर्तते कियच्च वैशिष्ट्यं वर्तते न के इदं तु स्वरूपं सिद्धान्ते आधुनिक खगोलशास्त्रे एवं च भौतिकशास्त्रे यादृशं प्रतिपादितं वर्तते तस्य अध्ययनं तस्य यद्वैशिष्ट्यम् आसीत् तत्तु मया भवतां समक्षम् उपस्थापितम् इदानीं फलितशास्त्रेऽपि शुक्रस्य अत्यधिकं महत्त्वं वर्तते कामकारकः पत्नीकारकः एवं च अन्यत् यद्वैशिष्ट्यं वर्तते सत् भोगविलासिनो युक्तः भोगस्य उपलब्धिः करोति तावत् शयनसुखस्य प्रतिनिधित्वं च करोति अयमेव एकः ग्रहः एतादृशः वर्तते यः द्वादशभावे अतीव सुफलदायको भवति शुक्रस्य द्वादशे संस्थितिः भोगादीनां शयनसुखादीनाम् अभिवृद्धिः करोति तर्हि प्रत्येकस्य ग्रहस्य यद्वैशिष्ट्यं भवति येन प्रकारेण तेषां सर्वम् अपि अशुभफलं शुभफलं च धार्यते पृथक् पृथक् सर्वग्रहैः तथैव शुक्रस्यास्य भवति इदानीं पश्यन्तु संस्कृतवाङ्मये शुक्रस्य ग्रहस्य यः पर्यायवाची नाम वर्तते फलितशास्त्रे संस्कृतवाङ्मये वा स वर्तते शुक्रः सीतः भृगुः भृगुपुत्रः दैत्यमन्त्री दैत्याध्यक्षः उशना भार्गवः काव्यः एतादृशः तत्र एतादृशानि बहूनि नामानि अमरकोशेऽपि प्रतिपादितानि सन्ति वस्तुतः आचार्य भृगोः ऋषिपरम्परायां यः भृगु ऋषिः वर्तते तस्य पुत्रो अयं शुक्रः वर्तते एतादृशी परम्परा अस्माकं पुराणेषु निबद्धा वर्तते वामनपुराणमतेन शिवस्य निकुम्भादिदैत्यैः सह युद्धसमये मृतापि दैत्यः भूयो भार्गवेण विद्यया जीवितः तदा शङ्करेण गणपतिमादृश्य भार्गवो बद्ध्वा आनीतः मुख्यमानेनोदरे स्थापितः स पुनः भार्गवस्य स्तुत्या शिश्नेन बहिः निःसारितश्च जेनास्य नाम शुक्रः सञ्जातः अस्तात् शिश्नेन समुत्पन्नोऽयं शुक्र नामधेयं जातम् अयम् अस्य ग्रहस्य यदि एतादृशी चर्चा अस्माभिः क्रियते चरहि कीदृशं स्वरूपम् अत्र भवति पश्यन्तु तावत् सृष्टिप्रक्रियायां जलतत्त्वेन सम्भूतः शुक्रः स्वकक्षायां शुक्रविमण्डलाख्यां क्रान्तिवृत्ताद् उभय दिशि सौम्ये जावे च विंशत्यधिकशतं परिकलापरिमितं
परम सर अंतर तुल्यम गच्छति एवमेव सिद्धांत शिरो मणि मणौ यदि अस्माभिः दृश्यते तर्हि त्रिंशत्यधिक शतकलामितम् एव वर्णितं वर्तते तस्य गतिः सूर्यतुल्या एव प्रतिपादिता वर्तते एवमेव स शुक्रस्य यद् वैशिष्ट्यम् अस्माकं समक्षं समुपयाति तद् बहु विस्तृतं वर्तते इदानीं पश्यन्तु भवन्तः शुक्रग्रहस्य फलितशास्त्रे बहु उपयोगः अस्माभिः कर्तुं शक्यते क्रियते च भारतीयज्योतिषशास्त्रस्य फलादेशपरम्परायां शुक्राधिपत्यक्षेत्रे तक्षशिला मृत्कावर्तो देशः बहुगिरः गान्धारः पुष्कलावर्तको देशः प्रस्थः मालवाः कैकेयः दशारणाः उसीनरः शिवयः प्रभृतयः बहवः देशाः तत्र प्रतिनिधिभूताः सन्ति येषां ज्ञानम् अस्माकं बृहत्संहिता प्रभृतिग्रन्थेषु द्रष्टुं शक्यते दृश्यते च ये खलु एवं न केवलं क्षेत्राणि एव वर्तन्ते अपि च तैः प्रभावितं यत् नदी वर्तते एरावती चन्द्रभागा एतेषाम् अस्थानम् अपि प्रतिनिधिभूतं वर्तते शुक्रग्रहसम्बन्धितम् एवमेव हस्तिनः अश्वः हस्त्याधिपतयः धनुर्युक्तः सुगन्धितद्रव्याणि पुष्पाणि अनुलेपनं पद्मराक्प्रभृतयः मणयः हीरकं विविध अलङ्करणानि च अस्य प्रतिनिधिभूतानि कारकाणि सन्ति न केवलम् एतस्यैव ज्ञानम् अस्माभिः कर्तुं शक्यते अपि च पद्मादयः सज्जा श्रेष्ठाः तरुणः स्त्रीणां पुष्पधूपमाल्यानुलेपनादयः मदनोपयोग्यवस्तूनि मृष्टान्नभुजो नरः मधुरभुजः विविध उपवनं जलं कामिनः यशस्विनः स्त्रीपतिसम्बन्धितं च विविधप्रकारकं ज्ञानम् एवं च विदुषां मन्त्रिणां क्रयविक्रयसम्बन्धित आजीविकानाम् अर्थात् व्यापारस्य यद् कर्म क्रियते व्यापारसम्बन्धितं यत् कर्म च भवति तस्य शुभाशुभत्वं तस्य प्रतिनिधिभूतकारकोऽयं ग्रहः वर्तते एवमेव तत्र कुम्भकाराः पक्षिणः त्रिफलः कौशेयपदो एवं च कम्बलः धौतकाशीयं सुगन्धितद्रव्यं सुगन्धितपत्रं नारिकेलं जातिफलम् एवं विविधं प्रकारकं सुगन्धितद्रव्या विविधप्रकारकानि सुगन्धितद्रव्याणि मलयचन्दनप्रभृतयः बहूनि एतादृशीनि वस्तूनि सन्ति येषां ज्ञानं शुक्रमाध्यमेन अस्माभिः कर्तुं शक्यते उदयास्तकाले नक्षत्रे नक्षत्रवशात् नाग गज ऐरावत वृषभ गो गज मृग अज दहनेति एवं नौ प्रकारकाः विधयः अपि संहितासु वर्णिताः सन्तु एवमेव तत्र त्रयोः मार्गाः षड्मण्डलानि अपि एतेन प्रभावितानि सन्ति अर्थात् शुक्रग्रहवशात् एतेषां सर्वेषामपि ज्ञानम् अस्माभिः सारल्येन तावत् कर्तुं शक्यते एवं यदि पश्यन्तु उत्तरवीथिषु शुक्रः सुभिक्षक्रद भवति एवं कुत्रचित् शुभकृत भवति कुत्रचित् अशुभकृत भवति कदा फलं सदिशति अर्थात् मध्यासु मध्यं फलदः अर्थात् स्वदशासु मध्यकाले यदा समायाति शुक्रः तदा फलकारको भवति यथा वरासरः उत्तरवीथिषु शुक्रः सुभिक्ष शिवकृद गतोस्तमुदयं वा एवं मध्यासु मध्यफलदः कष्टफलो दक्षिणास्थासु एवमेव बहुषु संहिताग्रन्थेषु प्रतिपादितं वर्तते शुक्रग्रहसम्बन्धितं वैशिष्ट्यं यदि सारल्येन अस्य वैशिष्ट्यम् अस्माभिः गृह्यते चेत् किं भवति वृषतुलाराशिरधिपति शुक्रः भवति इति सः स्वात्मगुणैः जातकस्य जीवने शुभत्वं स्वस्थानगत यद् वैशिष्ट्यं भवति तद् वैशिष्ट्याधारेण सुखं दिशं वा ददाति
यदि एतस्य विस्तृत चर्चा अस्माभिः फलित पक्षम अवलम्ब्य शुक्रस्य क्रियते चेत् स्पष्ट रूपेण परिलक्ष्यते तावत् पश्यन्तु चक्रेस्मिन् कीदृशं स्वरूपं भवति तस्य वृषतुला राशिः भवति तस्तु सप्त भावस्य कारकः वर्तते मीन राशिः ऊंच स्थानं वर्तते दश वर्षाणि एवं च दशा वर्षाणि तस्य विंशति वर्षं यावत् भवति एवं च तस्य नीच राशिः ऊंचात् सप्तमे जह भवति स भवति तावत् कन्या एवमेव जल तत्वस्य कारकः वर्तते तस्य मूल त्रिकोण राशिः भवति तुला एवं च तस्य ज्ञातिः जह भवति जातिश्च भवति स वर्तते विप्रकारकः अयं शुक्रः स्त्रीणां प्रतिनिधित्वं करोति शनि बुधौ तस्य मित्रग्रहौ वर्तेते गुरुभौमौ समग्रह एवं च तस्य यद् स्थानं वर्तते शयनगृहं वर्तते अयमेव कारणं वर्तते यत् शयनसुखस्य ज्ञानम् अस्माभिः शुक्रग्रहेण कर्तुं शक्यते क्रियते च यस्य शुक्रं तदा तादृशम् अशुभकारकं वर्तते तस्य शयनगृहे गृहबाधको भवति शयनसुखस्याभावः वर्तते सम्पूर्णेऽपि जीवने तथैव स भुनक्ति एवं च सूर्यचन्द्रौ शत्रुग्रहौ स्तः तस्य जीव इति संज्ञा विधीयते यदि मूलादि जीवानां संज्ञा क्रियते चेत् एवं च यद् वज्रं वर्तते तद् यत् हीरकं वर्तते तदेव रत्नमपि वर्तते इदानीं सर्वाति मूल्यकं यद् रत्नं वर्तते स वर्तते वज्रम् एवं च भृगुः इति पदेन यदि तस्य अवस्था अस्माभिः परिगण्यते चेत् किं भवति षोडश वर्षात्मकम् अयं तरुणः वर्तते एवं च यदि धातुः गणना क्रियते शुक्रस्य मुक्ता प्रभृति धातूनां प्रतिनिधित्वं करोति स्वच्छः स वर्तते अतीव सुन्दरं स वर्तते शिरसोदयः वर्तते एवं च शरीरे यादृशानि तत्त्वानि वर्तन्ते यद् तत्त्वं च वर्तते तेषु तत्त्वेषु शुक्रस्य प्रतिनिधित्वं स्वयमेव शुक्रः करोति अर्थात् शुक्रजनितवैशिष्ट्यं शुक्रजनितरोगं शुक्रजनितशुभाशुभफलं वा शुक्रग्रहेण ज्ञातुम् अस्माभिः शक्यते एवमव स यदि मानव अङ्गेषु एतस्य प्रतिनिधित्वकारकत्वम् अस्माभिः अधीयते यत् कालपुरुषस्य अङ्गविभागे कीदृशम् अस्य स्वरूपं वर्तते तर्हि कटिप्रदेशमुष्कयुगलस्य प्रतिनिधित्वम् अयं ग्रहः करोति तावत् जयुर्वेदप्रियः रजोगुणसमन्वितः अयं शुक्रः पितृलोकस्य एवं च प्रतिनिधित्वं करोति एवं च तस्य जे खलु या अधिदेवता वर्तते यश्च अधिदेवता वर्तते स वर्तते इन्द्रः तस्य प्रत्यधिदेवतारूपेण इन्द्राणि अपि विराजते एवमेव स्वरूपं वर्तते अस्माकं शुक्रस्य अन्येपि बहवः तत्र बहूनि वैशिष्ट्यानि सन्ति येषां प्रदर्शनं भवतां समक्षं मया क्रियते यत् त्रिदोषे कफकारकः वर्तते रसे कीदृशः वर्तते ऋतुश्च कीदृशः वर्तते कस्य तत्तावद् ऋतोः प्रतिनिधित्वम् अयं ग्रहः करोति एवं च कदा फलदायको भवति यथा मया उक्तं यत्र मध्ये फलदायको भवति अर्थात् मध्यदशासु तस्य शुभाशुभफलस्य उपलब्धिः वा अस्माकं जीवने भवति सन्ति एतादृशाः बहवः तत्र पक्षाः विचारणीयाः येन शुक्रग्रहस्य शुक्रजनितवैशिष्ट्यस्य ज्ञानम् अस्माभिः सारल्येन कर्तुं शक्यते एवं न केवलम् अस्माभिः शुक्रस्य यद् वैशिष्ट्यं प्रतिपादितं तदधिकृत्य एव किमपि उच्यते तावत् फलितग्रन्थेषु फलितपरम्परासु केचन योगाः अपि सन्ति तेषां योगादीनां निर्माणमपि शुक्रग्रहेण कर्तुं शक्यते भवति च यथा शास्त्रेषु अङ्गीकृतं वर्तते शुक्रविषये प्रतिपादितं च वर्तते यथा कफवातिको मधुरवाग् भृगुपुत्रः शुक्रसारश्च एवं स कुटिल असितमूर्धजो भवति तस्य स्वरूपमिवं प्रतिपादितं वर्तते एवमिव शुक्रग्रहं अङ्गीकृत्य स्त्रीणां ज्ञानं दम्पत्यजीवनस्य यद् वैशिष्ट्यं वर्तते तच्च यद् मूलं वर्तते
तम अधिकृत्य अपि प्रतिपादितं वर्तते रोगेषु शुक्रः कीदृशं रोगं जनयति तावत् स्त्री जनित प्रमेह रोगादि यथा इदानीं मधुमेह अत्यधिकः प्रभावितः वर्तते जगति मधुमेहस्य ज्ञानं शुक्रग्रहेण कर्तुं शक्यते मधुमेह ज्ञानं साफल्येन तावत् शुक्रस्य शुक्रेण प्रभावितं वर्तते शुक्रग्रह ज्ञानं विना मधुमेह प्रमेह प्रभृति मूत्र जनित रोगाणां ज्ञानं अस्माभिः न कदापि कर्तुं शक्यते एवमस्तु शुक्रस्य बहूनि संक्रमणस्थानानि सन्ति सूर्यबिम्बे एवं दृश्यन्ते फलिता फलित शास्त्रादतिरिक्त अपि सिद्धान्ते संहितायां च कीदृशम् अस्य स्वरूपं वर्तते कथं संक्रमणं भवति तावत् कथम् अस्माभिः एतस्य अध्ययनं करणीयं कस्मिन् मासे कीदृशं स्वरूपं चस्य भवति एतादृशं बहुवैशिष्ट्यमत्र प्रतिपादितं वर्तते पश्यन्तु तावत् कीदृशम् अस्य वैशिष्ट्यं तावद् अन्यद् वर्तते शुक्रग्रहम् अवलम्ब्य कथम् एतस्य अध्ययनम् अस्माभिः करणीयं वा यदि चक्रेऽस्मिन् पश्यन्तु तर्हि दिनाङ्क आधारेण दिनाङ्क दिनस्य अङ्कनं कृत्वा संक्रमणस्य कालान्तरं प्रतिपादितं वर्तते सारिण्यां पश्यन्तु तावत् कथम् एतस्य स्वरूपं प्रतिपादितं वर्तते जून् मासे कीदृशं भवति दिसम्बर् मासे कीदृशं भवति तावत् द्वादशमासेषु पृथक् पृथक् कीदृशं वैशिष्ट्यमस्य भवति एवं वक्तुं शक्यते इदानीं या सारांशिका वर्तते पाठस्यास्य यद् वैशिष्ट्यं च शास्त्रेषु अङ्गीकृतं वर्तते अस्य पाठस्य यद् तावद् मूलं वर्तते स वर्तते यत् शुक्र सौरमण्डलेषु शुक्रः बुधं विहाय सर्वेषां ग्रहाणां समीपतमः वर्तते अतीव सुन्दरम् अयं ग्रहः वर्तते सुन्दरस्वरूपम् अस्य ग्रहस्य प्रतिपादितं वर्तते एवं च यदि शुक्रस्य तापक्रमस्य अध्ययनम् अस्माभिः क्रियते चेत् अधिकतमं पञ्चपञ्चाशत् सेण्टिग्रेड् मितो एव भवति तस्य अप्रकाशितभागस्य तापक्रमः तावत् विंशति सेण्टिग्रेड् मितो एव भवति काले काले शुक्रस्य सङ्क्रमणं सूर्यबिम्बे दृश्यते अर्थात् शुक्रस्य सङ्क्रमणं सूर्यबिम्बे कीदृशं भवति एतदपि प्रतिपादितं वर्तते एवमेव शुक्रपृष्ठे वायुमण्डलस्य उपस्थितिः वर्तते एवमत्र प्रतिपादितं वर्तते शुक्रस्य परिक्षेपणशक्तिः तावत् एकतः अपि न्यूनतमो वर्तते शुक्रग्रहस्य लघुयुतिः प्राधान्यज्योत्यादीनां दिनाङ्कः अत्र प्रतिपादिताः सन्ति एवमेव अक्षभ्रमणस्य कालः सम्प्रति अपि यन्त्रमाध्यमेनैव ज्ञातुं शक्यते यतोहि समस्येयम् अधुनापि जटिलतैव वर्तते केशिनीमहोदयेन अस्य अक्षभ्रमणकालः तावत् त्रयोविंशति दिनात्मकः स्वीकृतः वर्तते एवमेव स्त्रोटर् महोदयेन तावत् तथैव परिकल्पितं वर्तते यदि अस्माभिः एतस्य अक्षभ्रमणकालस्य दिनात्मकवर्णनं येन प्रकारेण अत्र प्रतिपादितं वर्तते स तु बहु विस्तृतं वर्तते एवमेव शुक्रस्य यत् फलितजनितवैशिष्ट्यं भवतां समक्षं मया उपस्थापितं तदपि अतीव सौलभ्यकरम् अतीव महत्वपूर्णम् इति मन्ये तावत् अस्य शुक्रस्य यद् वैशिष्ट्यम् आसीत् यच्च स्वरूपं शास्त्रेषु अङ्गीकृतम् आसीत् भवतां समक्षं मया उपस्थापितं तावत् अत्रैव विरम्यते जयतु संस्कृतं जयतु भारत